हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव
सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः।